Welcome everyone to Harini's Ananda Margam. A margam is a continuum of the journey, a fulfillment, an achievement, and yet another step toward professional development in the art form. When any art form becomes a passion, one must pursue this art form to the fullest. It is a timeless and assured way of reigniting one's passion for the arts. Harini will begin with a Pushpa Samarpanam, where flowers are used as offerings to symbolize respect for this tradition. The dancer then goes on toward a descriptive kriti on Ardhanarishwara, the manifestation of Shiva as Prakriti and Purusha, symbolizing the all-pervasive, all-enduring nature of Lord Shiva. Ardhanarishwara portrays a perfect balance of male and female as equals, as Purusha and Prakriti, the feminine and masculine energies of the cosmos. This form of Shiva symbolizes the male principles of God as the essence of Shakti, the sacred feminine. Pushpanjali is in Ragam Jog, set to Adi Talam, a more contemporary composition by Sri Madurai R. Muralidharan, followed by Ardhanarishwaram, a kriti set in Kumudatkriya Ragam, Rupakatalam, a composition of one of the greatest trinities of music, Sri Muthuswami Dikshitar. Pushpanjali followed by Ardhanarishwara. Tam tajam tam tam dhit tam tajam dhin dhin tam tajam tom tom tajam jam jam ta dhit tam tajam tam tam dhit tam tajam dhin dhin tam tajam tom tom tajam jam jam ta tajam tam tam dim tam tajam dhin dhin tam tajam tom tom tajam jam
तजं तां तां दित्तां तजं धीं धीं तां तजं तों तों तजं जं जं तां जडुदगजडुद दित्तां तजं तां तां दित्तां तजं धीं धीं तां तजं तों तों तजं जं जं तां तजं तां तजं धीं तजं तां तत्ता तजं तजं झं झं तजं तत्तां तजं तां तजं धीं तजं तां तत्ता तजं तजं झं झं तजं तत्तां ततजं झं ततजं झं ततजं झं तां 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 तरि तरि तजं तण तण तजं जोणु जोणु तजं तां तगदां तरि तरि तजं तण तण तजं जोणु जोणु तजं तां तगदां तां तदां तदां तदगदां धीं तदीं तदीं तदगदिं तों तदों तदों तदगदों तजडु तदिमि तगजं तगजं तगदरि तजं तदण तदजं तदरि तदण तजडु तदिमि तां तगदरि तजं तदण तदजं तदरि तदण तजणु तदिमि तां तदरि तदण तजणु तदिमि तगदि कुतदिंगिण तुं तगदि कुतदिंगिण तुं तगदि कुतदिंगिण तुं तां तदरि तदण तजणु तदिमि तगतदिंगिण तुं तगतदिंगिण तुं तगतदिंगिण तुं तां तदरि तदण तजणु तदिमि तदिंगिण तुं तदिंगिण तुं तदिंगिण तुं तद्धित्तां तजं तां तां दित्तां तजं धीं धीं तां तजं तों तों तजं जं जं तां तजडु तगजडु तद्धित्तां तजं तां तां दित्तां तजं धीं धीं तां तजं तों तों तजं जं जं तां चाम्पेयं गौरादे चाम्पेयं गौरादे
शरीरकाये कर्पूर गौरार्ध शरीरकाय धम जठाधराय नमः शिवाय च नमः शिवाय नमः तजम तजम तकिट तदिंगणतु तकिट तदिंगणतु तकिट तदिंगणतु अर्धनारीश्वरं तजम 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 तत्तुम तदिंगणतु तत्तुम तदिंगणतु तत्तुम तदिंगणतु अर्धनारीश्वरं तकजम तकनं तकदिं तकजम तदिकिटतु तकजम तदिकिटतु तत्तत तकजम तदिंगणतु धनारीश्वरं तत्तरि तकजम तकदरि तकजम तुनुदरि तकजम तक्कदरि तकजम तक्कदरि तकजम तक्कदरि तकजम अर्धनारीश्वरं आराधयामि सततं अर्धनारीश्वरं आराधयामि सततं अत्रिभृगुवसिष्ठादिमुनिवृन्दवन्दितं श्रीयर्धनारीश्वरम् आराधयामि सततं अत्रिभृगुवसिष्ठादिमुनिवृन्दवन्दितं श्रीयर्धनारीश्वरम् आराधयामि सततं प्रभावम् अर्धयामलङ्कार विशेष प्रभावम् अर्धनारीश्वरी प्रियकरम् अर्धनारीश्वरी प्रियकरम् अभयकरं शिवम् अर्धनारीश्वरी
नागेन्द्र मणिभूषितम् मणिभूषितं नन्दितोरगारोहितं नागेन्द्र मणिभूषितं नन्दितोरगारोहितं नागेन्द्र मणिभूषितं श्री गुरु गुग पूजितं श्री गुरु गुग पूजितं कुमुद क्रियाराजनुतं श्री गुरु गुग पूजितं कुमुद क्रियाराजनुतं श्री गुरु गुग पूजितं कुमुद क्रियाराजनुतं आगमादिसन्नुतम् अनन्तवेदघोषितम् अमरीषादिसेवितम् आरक्तवर्णशोभितवदनारीश्वरम् आगमादिसन्नुतम् अनन्तवेदघोषितम् अमरीषादिसेवितम् आरक्तवर्णशोभितम् श्रीश्वरमाराध्यामि सततं मत्रिभृगुवसिष्ठादि मुनिवृन्दवन्दितं श्रीगर्दनारीश्वरम्